का दूध है। जो उसको पिएगा वही गरजेगा। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। राज्यसभा लोकसभयोः अद्य सूचीबद्धानां विधेयकानाम् अभ्युपगमनार्थं प्रशासनस्य प्रयत्नः। तत्रैव विपक्षिदलैः SIR इत्येतत् प्रकरणं समेत्य अनेकेषु प्रकरणेषु प्रशासनम् आलक्ष्य रचिता अस्ति प्रश्नव्यूहम्। अद्य प्रकाशितं स्यात् बिहारराज्ये प्रारूपमतदातृसूचिः। सेप्टेम्बर् मासस्य प्रथमं दिनाङ्कं यावत् पञ्जीकारयितुं शक्यते प्रतिदेवनां। नवमतदातॄणां संयोजनपरस्य अभियानस्य अपि भवेत् समारम्भः। अद्य प्रभृति परिवर्तिताः भविष्यन्ति अनेके नियमाः। UPI EMI इत्येताभ्यां सम्बद्धानि अथ LPG इत्येतेन सम्पृक्तम् अनुदानम् आलक्ष्य भवेयुः महत्त्वपूर्णानि परिवर्तनानि। UPI इत्येतस्मिन् अनुप्रयोगे भाराधिक्यस्य भवेत् प्रयासः। ट्रम्प इत्येषः अनेकेषु देशेषु प्रवर्तितवान् वाणिज्यिककरम्। 10.41% यावत् रेसिप्रोकल इति वाणिज्यकरपरे प्रवर्तनादेशे कृतवान् हस्ताक्षरणम्। केनडा देशम् आलक्ष्य 25% समेध्य 35% कृतङ्गतं वाणिज्यिककरपरं प्रवर्तनम्। क्रीडावार्तायां भारते इंग्लैंड दलयोः मध्ये पञ्चनिकषस्पर्धा समन्वितायाः श्रृङ्खलायाः पञ्चमी निकषस्पर्धा ह्यः ओवल क्रीडाङ्गणे आरब्धा। प्रथमे दिवसे भारतेन षट्स्तोभहानिपुरस्सरं 4,200 धावनाङ्काः समर्जिताः। इदानीं वार्ताः विस्तरेण। अद्य संसदः प्रावृट् सत्रस्य 10मं दिनम् अस्ति। तावत् लोकसभायाम् अद्य विधेयकत्रयम् अभ्युपगमनार्थं सूचीबद्धमस्ति। अत्र गोवा राज्य विधानसभायाः निर्वाचनक्षेत्रेषु अनुसूचितजनजातीनां प्रतिनिधित्वसमायोजनपरं विधेयकं, वाणिज्यपोतपरिवहनविधेयकम् अथ भारतीयपत्तनविधेयकम् आलक्ष्य विचारः समाचरितः स्यात्। तत्रैव राज्यसभायाम् अद्य एकम् ऐषमः समुद्रद्वारा वस्तुवहनविधेयकं चर्चार्थं सूचीबद्धमस्ति। एतेन सहैव उच्चसदने गृहमन्त्रालयपक्षतः मणिपुरे राष्ट्रपतिशासनस्य संवर्धनपरः वैधानिकप्रस्तावः प्रस्तुतः स्यात्। एतेन सममेव सदनयोः सांसदाः विभिन्नसङ्कल्पाः अपि उपस्थापयेयुः। राज्यसभायां तावत् गतदिने ऑपरेशन सिन्दूर इत्येतद् विशेषाभियानमालक्ष्य समाचरिते चर्चावधौ संसदीयकार्यमन्त्री किरेन रिजिजू इत्येषः विपक्षिदलानि आलक्ष्य वाक्प्रहारं कृतवान्। असौ उक्तवान् यत् विपक्षिदलैः प्रधानमन्त्रिणः ऑपरेशन सिन्दूर इत्येतस्मिन् विशेषाभियाने प्रत्युत्तरम् अभियाचितम्। तावत् प्रधानमन्त्री मोदी 240 निमेषाधिकैकहोरावधिं यावत् विस्तृतं प्रत्युत्तरं प्रदत्तवान्। उन्होंने कल प्रधानमंत्री जी को जवाब देने के लिए कहा। परसों ही लोकसभा में 1 घंटे और 42 मिनट तक प्रधानमंत्री जी ने पूरा खुल करके देश के सामने में अपना बात सदन के माध्यम से रखा और गृह मंत्री उस पूरे संबंधित जो चर्चा हुए उसको जवाब देने के लिए वो सक्षम है। तो जो गृह मंत्री जी ने जो जवाब दिया तो उन्होंने ऑब्जेक्शन किया, इसीलिए लीडर ऑफ द हाउस ने क्लेरिफिकेशन किया कि 2008 में भी प्रधानमंत्री मनमोहन सिंह जी ने जवाब नहीं दिया था, उस समय भी गृह मंत्री जी ने जवाब दिया था। अग्रेसरामः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः देवघर एम्स इत्येतस्य प्रथमदीक्षान्तसमारोहे मुख्यातिथित्वेन सम्मिलिता अभवत्। अत्रान्तरे राष्ट्रपतिवर्या दीक्षान्तसमारोहे MBBS इत्येतत् उपाधिं प्राप्तवद्भ्यः 48 छात्रेभ्यः पदकानि प्रमाणपत्राणि च प्रदत्तवती। कार्यक्रमं सम्बोधयन्ती राष्ट्रपतिवर्या छात्राणाम् उत्कर्षभविष्यम् उद्दिश्य शुभकामनाः प्रदत्तवती।
प्रिय विद्यार्थियों, एम्स में प्रवेश पाना और यहाँ शिक्षा प्राप्त करना इस बात की गारंटी माना जाता है कि आप एक कुशल डॉक्टर बन गए हैं। आपको एक सक्षम तथा कुशल डॉक्टर के साथ साथ एक अच्छा डॉक्टर भी बनना है। एक अच्छा डॉक्टर को शार्प क्लिनिकल सेंस के साथ साथ सेंसिटिव कम्युनिकेशन की क्षमता भी होना चाहिए। हम सबने देखा है कि कुछ ऐसे डॉक्टर होते हैं जिनसे परामर्श करने के बाद पेशेंट और उनकी परिवारजन बेहतर महसूस करते हैं। आप अपनी डायग्नोसिस या सर्जरी में पूरी तरह क्लिनिकल रहिए, लेकिन अपने व्यवहार में आप सिंपैथेटिक रहिए, सहानुभूति के साथ अपनी सलाह दीजिए। केन्द्रीय मन्त्रिमण्डलस्य ह्यस्तनविनिर्णयान् आलक्ष्य केन्द्रीयमन्त्री अश्विनी वैष्णवः वार्ताहरान् सम्बोधितवान्। तेन सूचितं यत् केन्द्रीयमन्त्रिमण्डलेन 6 विनिर्णयाः गृहीताः सन्ति, यत्र कृषकैः सम्बद्धं विनिर्णयद्वयम् अथ रेलवे इत्येतेन सम्बद्धं विनिर्णयचतुष्कम् अभवत्। तेन उक्तं यत् प्रशासनं कृषकाणां विकासाय प्रतिबद्धं सत् देशम् आत्मनिर्भरं विधातुं सततं यतते इति। अद्य बिहारराज्ये प्रारूपमतदातृसूचिः प्रकाशिता स्यात्। तावत् सेप्टेम्बर् मासस्य प्रथमं दिनाङ्कं यावत् प्रतिदेवनानां पञ्जीकरणं विधातुं शक्यते। एतेन सहैव नवमतदातॄणां संयोजनपरस्य अभियानस्य अपि अत्र भवेत् अद्यैव समारम्भः। निर्वाचनायोगेन तावत् उद्घुष्टमस्ति यत् परिदेवनानाम् अन्तिमनिस्तारः जनपदाधिकारिणः अथ मुख्यनिर्वाचनाधिकारिणः एव कर्तुं शक्नुवन्ति इति। UPI EMI इत्येताभ्यां सम्बद्धानि अथ LPG इत्येतेन सम्पृक्तम् अनुदानमालक्ष्य भवेयुः अद्य महत्वपूर्णानि परिवर्तनानि। तावत् अद्य प्रभृति एव प्रवर्तितानि भवेयुः एते सर्वे अपि नियमाः UPI इत्येतस्मिन् अनुप्रयोगे भाराधिक्यस्य न्यूनीकरणाय वस्तुतः एतानि परिवर्तनानि क्रियन्ते। राज्य विधानसभाः आंकिकीय दृष्ट्या भाषागत दृष्ट्या च समावेशित्वेन भवेयुः, तदर्थं केन्द्रप्रशासनेन बृहत्तमः पदक्रमः समुत्थापितः। एतां सूचनां लोकसभायां लिखिते उत्तरे संसदीयः कार्यराज्यमन्त्री अर्जुन राम मेघवालः प्रकाशितवान्। नेशनल ई-विधान एप्लिकेशन नेवा इत्यत्र अनुप्रयोगे 9 प्रविधिपराः सुविधाः संयोजिताः सन्ति, याभिः देशस्य सर्वासु भाषासु विधायिकार्याणि सुगमतया समाचरेयुः। एतेन पदक्रमेण नेवा इत्याख्यं वेबपटलं साम्प्रतं देशस्य 22 अनुसूचितभाषाभिः सममेव आङ्ग्लभाषायामपि उपलब्धं भविष्यति। एतदर्थं प्रक्रियायां भाषिणी इत्याख्यः भाषानुवादप्रविधिः एकीकृतः अस्ति। नवदिल्ली स्थिते अखिल भारतीयायुर्विज्ञान संस्थाने अनतिचिरम् एव मिरेकल ऑफ माइंड इत्येतस्य कार्यक्रमस्य आयोजनम् अभवत्, यत्र प्रसिद्धः आध्यात्मिकगुरुः सद्गुरुः चिकित्साक्षेत्रीयैः विद्यार्थिभिः विशेषज्ञैः च सह संवादं साधितवान्। वस्तुतः एतस्य कार्यक्रमस्य आयोजनोद्देश्यं मानसिकस्वास्थ्यानुगुणं चेतनाध्यानयोः महत्त्वविषये जागरूकतावर्धनम् आसीत्। चिकित्साक्षेत्रीयैः विद्यार्थिभिः विशेषज्ञैः च सह संवादं साधयन् सद्गुरुः बोधितवान् यत् चिकित्सकाः सन्तुलनसहिताः करुणामयाः मनुष्याः भवेयुः इति। इंदिरा गांधी राष्ट्रीय कलाकेन्द्रं भगवद्गीतायाः अथ भरतमुनेः नाट्यशास्त्रस्य यूनेस्को मेमरी ऑफ द वर्ल्ड इत्यत्र समावेशनम् उद्दिश्य 2 दिवसीयां राष्ट्रियां संगोष्ठीं समायोजितवत्। एतस्याः संगोष्ठ्याः उद्घाटनसत्रं नवदिल्ली स्थिते अम्बेडकर इंटरनेशनल सेंटर इत्यत्र आयोजितं गतम्, यत्र केन्द्रीयः संस्कृतिपर्यटनमन्त्री गजेन्द्रसिंह शेखावतः मुख्यातिथित्वेन उपस्थितः अवर्तत। कार्यक्रमस्य अध्यक्षतां च इंदिरा गांधी राष्ट्रीय कलाकेन्द्रस्य अध्यक्षः पद्मभूषणः रामबहादुर रायः कृतवान्। संगोष्ठीं सम्बोधयन् गजेन्द्रसिंह शेखावतः प्रतिपादितवान् यत् भगवद्गीता ज्ञानं 500 वर्षेभ्यः सततं प्रासङ्गिकम् अस्ति अथ अग्रेपि सर्वथा प्रासङ्गिकम् एव स्थास्यति इति। ह्यः तावत् भगवद्गीतायाः नाट्यशास्त्रस्य च विद्वांसः व्याख्यानादिकं विहितवन्तः।
निखिले अपि संसारे भारतीय ज्ञानपरम्परायाः विशेषतः गणितविज्ञानादिविषयाणां समुत्कर्षः द्रष्टुं शक्यते। अत एव संस्कृतादिज्ञानविज्ञानाधृताः जागतिकाः अनेके विभागाः अस्माभिः दृश्यन्ते एव। तावत् ब्रसेल्स् विश्वविद्यालये भारतीयगणितगौरवविषयमपि अध्यापयता आचार्येण सह अचिरादेव संवादं साधितवान् अस्मदीयः सहयोगी डॉक्टर नारायणदत्तमिश्रः। 19 विश्वसंस्कृतसम्मेलनस्य अनुषङ्गेण अद्य साधितसम्पर्कः अस्ति। कश्चन विशिष्टः विद्वान् ब्रुसेल्स् विश्वविद्यालये कार्यरतः, तस्य नाम जॉन् मिशेल् डिलियर् अस्ति। तेन सह एव संवादं विधाय वयं तत्र ज्ञातुकामः यत् भवान् ब्रुसेल्स् विश्वविद्यालये ब्रुसेल्स् यूनिवर्सिटी इत्यत्र भवान् पाठयति, तस्मिन् विषये कृपया। I'm teaching history of mathematics at the university, and I also have a little course about Sanskrit mathematical texts. So I train some people to be able to read mathematical texts in Sanskrit. That's in that field that I made my PhD 25 years ago. तस्य विवरणं दातुं शक्नोति? In fact, I'm teaching history of mathematics from the beginning, let's say the Mesopotamian, the Egyptian, the Greek, and then of course up to the Arabs, India, and Europe. And in Sanskrit, I've been working on different texts, but especially on the translation into Sanskrit made at the Jai Singh's court in the beginning of 18th century from Arabic. So they translated the Euclid elements, also the Almagest by Ptolemy, and all different texts also about astrolabes. So that's my field. तर्हि एष महोदयः आसीत् येन महोदयेन तत्र विषये उद्बोधितं यत् कथं भारतीयप्रभावः गणितस्य इतिहासे अस्ति। ट्रम्प इत्येषः अनेकेषु देशेषु वाणिज्यिककरं प्रवर्तितवान्। एतदनु केनडा देशमालक्ष्य 25% समेध्य 35% वाणिज्यिककरपरं प्रवर्तनम् अभवत्। संयुक्तराज्यामेरिका पक्षतः उक्तं गतं यत् केनडा देशः मादकौषधानां निस्तारणे न किमपि तथा विहितम्, अतः तत् प्रत्युत्तरे एवं विहितम् अस्ति इति। क्रीडावार्तायां भारतेङ्ग्लैण्डदलयोः मध्ये पञ्चनिकषस्पर्धा समन्वितायाः श्रृङ्खलायाः पञ्चमे निकषस्पर्धा ह्यः प्रभृति लण्डन् नगरस्य ओवल् क्रीडाङ्गणे आरब्धा। ह्यः दृष्टिबाधिते प्रथमे दिवसे भारतेन 6 स्तोभहानिपुरस्सरं 4,200 धावनाङ्काः समर्जिताः सन्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।